कलङ्गविजयिनां सैनिकानां मनोबलवर्धनाय पारितोषकाणि यथातृप्ति वितरितानि। तथा च पाटलीपुत्रमागत्य सेनाध्यक्षसुधन्वनः परिवारजनाय विपुलः रत्नराशिः प्रेषितः। परं तस्य परिवारेण तत् प्रत्याख्यातं। पुत्रशोकेन शोकाकुलः सुधन्वनः पिता सुधर्मा सपरिवारम् आत्मदाहं कर्तुं कृतनिश्चयः। एतदाकर्ण्य राजराजेश्वरः चण्डाशोकः तत्र उपस्थितः। आत्मदाहात् तं पितरं सुधर्माणं निवारितवान्। ततः निशस्त्रेण कथं साम्राज्यशासनं करणीयमिति विचिन्त्य राजा अशोकः कुलगुरुं पथप्रदर्शकं महर्षिं सर्वज्ञम् उपसरति। महर्षिः सर्वज्ञः तं राजाधिराजं न शस्त्रेण अपि तु चारुहासेन विश्वविजयं प्राप्तुम् उपदिशति। निःशस्त्रविजयक्षमता तपसा एव सुलभा इति आदिशति। अथ हिमालये तपोबलेन अशोकः ईशित्वं वशित्वञ्च विभूतिद्वयं लभते। न केवलं मानवस्य अपि तु प्राणिमात्रस्य सेवां करिष्यामि कायेन वाचा मनसा च लोकहितं करिष्यामि इति देवगणस्य सम्मुखे अशोकः प्रतिज्ञां करोति। तेन च देवप्रसादेन अशोकः प्रियदर्शी इति कथितः। अयं कथासारः विद्यते। अनुक्षणमेव श्री सदाशिव परिसर छात्रैः अभिनीयते अशोकविजयम् इति रूपकम्। एतेषां प्रोत्साहनं वयं करतलध्वनिना एकवारं करिष्यामः। अशोकविजयम्।
इदानीं भवतां पुरस्तात् अभिनीयते अशोकविजयम् अशोकविजयम् सर्वप्राणिस्वसौमनस्य लहरीम् उल्लासयन् लीलया राज्ञां युद्धरतो विधाय विरतिम् विद्रावयान् शात्रवान् कल्याणार्णवशोधवीचिनिचैः शान्तिं समोजुम्भयन् कश्चित् कल्पतरोर्दयामय वपुः भूयात् अशोकः शिवः भूयात् अशोकः शिवः भूयादशोकः शिवः
विज्ञानमित्यन्वर्तिकर्तुं प्राप्तावसरा वयम् आत्मानं धन्यं मन्यामहे। शृण्वन्तु भवन्तः, शृण्वन्तु भवन्तः। अद्यावधि सार्वभौम नरेन्द्रमण्डले स्व अवदानेन शिखरीभूतस्य राजर्षेः अशोकस्य शीलेन न तु शस्त्रेण विश्वविजयो भवेत् इति नाट्येन भवतां सत्त्वसंवर्धनाय प्रयोक्ष्यते। तदधिकृत्य अशोकविजयम् इति नामधेयं नाटकं कविवरेण श्रीरामजी उपाध्यायेन अभिनयार्थम् अस्माकम् उपनीतम्। परिपार्श्वक अये परिपार्श्वक, परिपार्श्वक अये परिपार्श्वक। परिपार्श्वक अये। आर्य मिश्र, अहम अत्र अस्मि। आर्य, श्रुतं मया भवतो अभिनवनाटकस्य अशोकविजयस्य प्रयोगविज्ञापनम् भास कालिदास विशाखदत्त भवभूति प्रभृतीनां सुप्रथित यशसां प्राक्तन कविवराणां नाटकानि विहाय कस्मात् कारणात् भवतो अभिनवनाटके समादरः। भवता न सम्यक् अवधारितं मे विज्ञापनवचनम्। प्रेक्षकाणां सत्त्वसंवर्धनाय अपूर्वं प्रभविष्णु इदम् अशोकविजयं नाटकमिति तत्रास्ति मे अभिनिवेशः। वर्तमानयुगे भारतं पुनरपि गौरवयितुं सामाजिकानां सत्त्वसंवर्धनात्मकं प्रयोगम् अभीष्टतमं मन्ये। सत्यमिदं भवतो वचनम्। इदानीन्तने भारते राष्ट्रस्य चारित्रिक अभ्युदयाय ईदृशानां नाटकानाम् अभिनय सुतराम् आवश्यकः। तर्हि प्रेक्षकाणां परितोषाय प्रवर्त्यताम् अशोकविजयस्य प्रयोगः।
परितोषः पितृपितामह विजयपथम् अनुवर्तमानोऽहं कलिङ्गराज्यं पराजितवान् अस्मि। सम्प्रति तस्य राज्यं मम साम्राज्यस्य अङ्गीभूतम्। कलिङ्गस्तु मया आसम्। तेषां स्वायत्तीकरणेन मम मगधराज्यं बृहत्तमं मम सैनिकैः अनुपमः पराक्रमः प्रदर्शितः। अयं स कालः यदहम् आत्मानं विश्वविजयाय नियोजयामि। महाराज, सेनाध्यक्षः प्रतिहारम् उपस्थितः अत्र भवतो दर्शनं प्रतीक्षते। नाहं महाराज इति सम्बोधनीयोऽस्मि। ह्यस्तनदिनं यावत् महाराजा आसम्। कलिङ्गविजयात् परं राजाधिराजोऽस्मि। राजाधिराज क्षम्यताम्। सेनाध्यक्षं प्रवेशय। राजाधिराज विजयता भवतः पराक्रमेण अस्माभिः कलिङ्ग विजितः। अत्र भवतः सेना जगतिं वसुमानयितुं सज्जिता। प्रयाणां तु कर्तव्यम्, किन्तु कलिङ्गविजयिनः सैनिकाः अपरितोषाः पुरस्करणीयम्। आं महाराज, अस्तु, अहं स्वयमेव परितोषिकराशिं वितरयिष्यामि। यथा महाराजाय रोचते। दानकार्यं प्रारभ्यताम्। सम्प्रति पाटलिपुत्राभिमुखं गन्तव्यम्। कार्यार्थमस्मिन् अवहितोऽस्मि। श्रीमतः सुधन्वनो रोजनान् मिलित्वा राजदूतः प्रत्यागतः प्रतिहारे भवन्तं प्रतीक्षते। तदिदं प्रवेशय।
सुधन्वकुटुम्बकस्य वृत्तान्तं सूचयतु। न खलु किमपि शोभं तत्र निवेदनमस्ति। का वार्ता इति सत्वरं वद। मया प्रेषितं पारितोषिकं सुधन्वकुटुम्बेन गृहीतम् इति अहं मन्ये। पारितोषिकराशिं समर्पयितुम् आवां गतो न च तैः स्वीकृतः। किं कुर्वणास्ते वर्तन्ते? उपद्वारं तेषां चिता सञ्चितास्ति। तत्र ते आत्मदाहं कर्तुं व्यवसिताः। अत्याहितं विपरिणमति मे कार्यार्थः। तथापि अस्मिन् राशि विघ्ने सति तस्य निराकरणाय मम उत्साह उद्रम्यमाणः। पापादस्मात् सुधन्वकुटुम्बकं गमयिष्यामि। दिवंगतपुत्राय मुखाग्नि अत्र भवता इहापि यथा कालम् अस्माकं चिता प्रज्वलनाय भवतः उपस्थित्या अनुगृहीता वयम्। किन्तु नाहं चिता प्रज्वलयितुम् आगतः। भवता चिताहरण अवरुद्धुं चरमाणहम् उपस्थितोऽस्मि। अत्र भवतः कलिङ्गयुद्धेन वयम् इह लोके पुत्रमिलनात् वञ्चिताः। सम्प्रतीतं मिलितुं परलोकं गन्तुकामाः। तत्रापि भवता वयम् अध्यामहे। नहीं नहीं नहीं, भवान् तु सुयोगस्य श्रेष्ठ योद्धा। कुतो इदानीं प्रहर्षकाले भवन्तः सन्ताः? शान्तम्। युयुत्सा वस्तुतः पापमयी प्रवृत्तिः लोकं संहरति, विपदब्धौ निमज्जयति च। पुरुषैव स्वाभाविकी प्रवृत्तिर्लोकं संधारयति। तां विपर्यास्य युद्धं प्रशस्यते। किं वदति भवान्? कलिङ्गविजयः अस्माकं न गौरवाय? भवदीय युद्धप्रयाणम् इह अभिनन्दनं नार्हति। कलिङ्गसङ्ग्रामे रणशिरसि हतानां सैनिकानां बहुकोटयः सहधर्मिण्यो विधवीभूताः। तेषां पुत्रपुत्राः, माता पितरः, भगिन्यो भ्रातरश्च निराश्रिताः शरणार्थिनः संवृत्ताः। शोचन्तु भवन्तः तादृशं कारुणिकं विलापदृश्यम्।
लक्ष्येन्द्रादपि बृहत्तर विश्वविजयोद्योगं करिष्यामीति। मां प्रति भवता एतावता युद्धावरोध वचनेन अलम् ततो मे भीषम् आत्मग्लानिर्जनितम्। कमन्यं श्रावयिष्यामि युद्धविषयकं स्व अनुभूतार्थं। भवता श्रवणीयमेव मे वचनम्। भवान् लक्ष्येन्द्रम् अनुवर्तमान आक्रमणकाले तस्य सदृशं नृशंसम् सप्रत्यावर्तनपथं निष्कण्टकं विधातुम् अतिलक्ष्यान् नागरिकान् पाटेषु बन्दीकृत्य नागाश्वैः तान् विवर्ज्य अग्रे सरति स्म। पूर्वम् अन्धीभूतोऽहं संयुतकृतयोः भवति दुष्केशनेन वैशिष्ट्यम् अवाप्तवान् अस्मि। इदानीं निष्कपटं मे प्रतिभाति यद् राजोचितं विश्वभूषणं तदैव सम्पश्यते। युद्धसाधकम् अस्त्रं शस्त्रं दण्डानिकं सर्वथा त्यजेत्। आजीवनं निशस्त्रमेव प्रजा आराधयिष्यामि। ज्ञापयतु, अहं भवतः सर्वं समिहितं साधयिष्यामि। मां सीताहरणं मा कुरु इति मे प्रार्थना। यथाग्रचितं भवति, यथाग्रचितं भवति। अन्तः सिद्धं कार्यम्। विघ्नवद्या खलु पार्थिव अर्थसिद्धया। परमार्थतो असिधाराव्रतं मया अङ्गीकृतं। यन्नाम निशस्त्रीभूय विशालसाम्राज्यस्य प्रजा परिपालनं विश्वविजयं च समं साधनं। किं कर्तव्यमूढस्ति तो? किं कर्तव्यम्? मम पूर्वजाः पथप्रदर्शन हेतोः महाप्रभावं मनस्विनं राजगुरुं सर्वज्ञं वचस्तु। अहमपि तस्य सविधे गच्छे। द्वाराध्यक्ष पिता आया है।
संशयसागरे निमग्नोऽहम् आत्मानम् ऊर्ध्वतुम् अत्र विश्वजनवस्थलो भवान् विश्वोद्धाराय परमेश्वरेण सृष्टे अस्ति कथं कारं संशयालुः दृश्यते मत्सङ्कल्पानुवर्तिनीं घाटयतु ततो मे निसंशयं प्रवर्ते अहो प्रच्छन्नरत्नता पृथिव्या भवान् आत्मानं न वेत्ति भवादृशो निखिल जगते सम्प्रियता प्रदायकः परव्यसनपहारको लोकोत्तरो न जातो न जनिष्यते वा भवत्याम् अप्रतिमो राजाधिराज न शस्त्रेण अपि तु चारुहासेन विश्वविजयं लक्ष्यते भवतः ब्रह्मविष्णुवाणी शीलोत्कीर्णा सती मानवतायाः मानसे शाश्वतम् अनास्यं च वर्धिष्यति भवतो राजत्वं भारते भारतीय संस्कृतेः अनन्तं सिंहनादं व्यापयिष्यति श्रमेण तपसा योगबलेन च भवान् परव्यसनसहायः जगतः प्रियदर्शनो भविष्यति महर्षे एतत् सर्वं सम्भविष्यति श्रद्धस्तु सौम्य श्रद्धस्तु प्रणिधानेन प्रत्यक्षमिव भवतः भविष्यति पश्यामि यथा भगीरथः तपसा स्वर्गात् गङ्गाम् अवतार्य तां सर्वलौकिकीं विधातुं तयोः लोकार्पणं यथा तथैव भवान् तपसा प्रकामविभूतिं शान्तिं च संचित्य तयोः लोकार्पणं विधास्यति तपसा भवता ईशित्वं वशीत्वं च विभूतिद्वयं लब्धं वशीत्वेन अनायासं शत्रवोऽपि वशीकरिष्यन्ति ईशित्वेन परमेश्वर्याः शक्तिः लप्स्यते तया यथा भगवन् चराचरं तथैव भवान् सर्वलोकान् सञ्चारयिष्यति ततो भवतो धर्मचक्रं प्रवर्तयिष्यति धर्मचक्रम् अशोकचक्रम् धर्मचक्रम् अशोकचक्रम् धर्मचक्रम् इतः शृणोतु पशुपक्षिणां विरामम् इमे प्राणरक्षार्थं भवतः पद्यशालातो अत्र श्रवणमुपगतम् महर्षे कथं भवता इदं वृक्षं विज्ञातम् अहं तेषां वाणीम् अवैमि महर्षे ते किं वदन्ति भवन्तम् अन्तरेण ते उवाच्यवादान् वदन्ति स्वयमेव अवधारयतु नित्यं वयं लक्षाधिका भवता आदेशेन विकृत्य महे कथन्नामस्मकं सावकापि भवतः दयपत्रं न भवन्ति अस्माकं वधेन लुप्तपोषणवृत्तयः ते सावकाः असहाया अस्मान्नन्विष्यन्तः कालकवलिता भविष्यन्ति भवतः आत्मपोषणाय जीवनवृत्तये च अस्माकम् उपकारः
कथं न स्मर्यते? अहो धात्रा सृष्टं भवति हृदयं वज्रकठिनम्। एषः अजः पाकशालातः पलायमानः वर्तते। एवं सत्यमेव, प्रतिदिनं मम बद्धशाला तु देवानां भोगाय पशुपक्षिवरः प्रचीयन्ते। शेषा लक्षाधिक राजकीय पाकशालायां भोज्यार्थम् उपनीयन्ते। अस्ति मे जीवनं भोगातकः अस्य वधः नास्ति। अद्यादारभ्य मम राज्ये पशुहत्या न भविष्यति। पशुहत्या न भविष्यति, पशुहत्या न भविष्यति, पशुहत्या न भविष्यति। भवतः राज्ये पशुपक्षिणापि निर्भयं वर्तयन्तु इति मम उपदेशः। पूर्वगतो मया भवतः उपदेशः। साधुवस्त साधु, युक्तरूपं व्रतं एतत् मौर्यवंशवतंसानाम्, अपि च पापे क्षीणे यथा कालं पुण्येन युज्यते। हिमालये देवान् प्रणयोपास्य च तेभ्यो विभूतिम् उपलभ्य प्राप्तोदयः शाश्वतम् अभीप्सितं प्रतिपद्यते। इदं लग्नं शुभं भवतः कार्यार्थसिद्धये प्रतिष्ठता। शुभास्ते सन्तु पन्थानः।
अशोकः तापसरूपधरः सम्प्रतिः ललितपल्लवे लता भवने समस्यन् नास्ति। अद्य अन्तिमदिवसस्तस्य तपसः तस्योर्जिततपसा उपासनया च परं प्रीता ब्रह्मादयः अतीतेव अग्रेव तस्मै मङ्गलकारी विभूतिः लम्भयिष्यन्ति। समावर्तनं संस्कारं विधास्यन्ति च। अपूर्वमेव एतासां समावर्तनं मया दृष्टं श्रुतं वा नास्ति? सखी मयापि नास्ति दृष्टं, किन्तु श्रुतमेव यत् अस्मिन् हिमप्रदेशे पुरा देवाधिदेव ब्रह्मा विष्णुः शिवश्च तपः तप्त्वा त्रैलोक्य शासनक्षमतां प्रापद्यन्त। त्रेतायुगे मानवलोकात् तत्र समागतः भगीरथः तपसा स्वर्गङ्गाम् अवतारयत्। अभिनवः अशोकेन अपि कश्चित् सिद्धयः अधिगताः यथा सप्रेम्ण स मानवतायै पुण्यपदवीम् उपस्थापयत्। दिष्ट्यमर्थत एकी पदलङ्घनोत्सुक अशोकः मनोरथ सम्पत्य स मानवतायै स्तूय अलौकिक विभूतीनां करिष्यामीति कृतसङ्कल्पः। इयं तस्य दैनादिनी धर्मचर्या लोकहिताय प्रभविष्यति। ब्रह्मणे नमः। बहुफलते तपोव्रते अस्माकं चिरालभिषित संकल्पः त्वयि उदितसिद्धयः परिणामयिष्यति। सम्प्रति तपसा अर्जितं तत्त्वज्ञानं ते ददामि। विश्वमिदं सचराचर ब्रह्मणः प्रतिरूपमिति ते प्रतिभास्यति। तत्त्वमसि।
विष्णवे नमः। वत्स अशोक तुभ्यमहं सूयां विश्वरूपां विभूतिं प्रयच्छामि। तया त्वं चराचरं क्षुत्तृषाति रागद्वेषभ्योः विमुच्य आत्मवत् निसहः विभास्यसि। पुत्र अशोक दानमेव कलो जुगे इति आदर्शयन् स्वया यौगिक विभूति तुभ्यं परिददामि। दायित्वम् ईशित्वा वसित्वा प्रपन्न भूलोके सकल चराचरम् ईश्वरवत् भ्रामयिष्यसि। तेजस्वी भव वत्स अशोक यशस्वी भव। कल्याणमस्तु। वत्स अशोक तपसा त्वं देवानां प्रियः सम्भूतः वयं त्वां देवानां प्रियः इत्युपधिनाम् अलङ्कुर्मः। त्वं जगतः प्रियदर्शोऽसि अनेन अतिशयेन तव प्रियदर्शी नाम सार्थकं रोचयिष्यति। देवानां प्रियः प्रियदर्शी अशोकः देवानां प्रियः प्रियदर्शी अशोकः देवानां प्रियः प्रियदर्शी अशोकः। ब्रह्मदेव विश्वे राष्ट्राधिपाः मैत्री भावपूर्ण लोकहितकामया समाचरन्तु। एवमस्ति। भो भो शृण्वन्तु भवन्तः पौरजानपदाः महामन्त्रिणः समायान्ति। देश विदेशेभ्यः महाराजाः समायान्ति। ग्रीग्देशनरेशः अन्तियोग
जयतु जयतु महाराजः अशोकः। मम प्रियतनाः राजानः, अद्य मे परितोषः। राजाधिराज विजयता भवतः तपसाधनोदकेन रूपशीलं च माधुर्येण बहुमतस्य अस्माकं साम्राज्यं विद्या कापि अनिर्वचनीया अभिक्षा विभाति। अतः भवतः तपसाधनमात्रेण अस्माकं राज्यं जनपदः राजधानीं च सुखसम्पदा वैपुल्यम् अवाप्नुवत्। ओ राजानः, कलिङ्गयुद्धात् अनन्तरं मया ज्ञातम्, अहं स्वदेशे कदापि न योत्स्ये। विदेशेष्वपि प्रजा राजानः युद्धाग्नौ मा सलवीभवतु इति प्रकल्पयिष्यामि। कारुण्यनिर्भरं भवतः अमृतवचनं, भवतः कीर्तेः श्रवणात् दर्शनात् च सम्प्रति वयं युद्धसमारम्भात् विरता वन्तम् अनुवृत्ताः। न तु केवलं मम साम्राज्यस्य, विश्वस्य सर्वाः प्रजाः मम सन्तानः एव परिपाल्यन्ते। अहो विश्वजनवात्सल्यम्, अत्र भवतः महाराज अशोकस्य अस्मान् भूयिष्ठं वासयति। अस्माकं करणीयम् अवशिष्यते। अत्र कुलगुरुः किम् अभिलषति? इतः परम् अहं किं वादामि, तथापि इदमस्ति। धर्मचक्रं प्रवर्तयिष्ये, धर्मचक्रं प्रवर्तयिष्ये, धर्मचक्रं प्रवर्तयिष्ये। रम्या स्यात् प्रकृतिः परार्थघटिका, सौख्यस्य भूमास्पदा। लोको विस्मरतात् परस्परगता, वैरिता विश्वः सर्वहितं तनोतु नितरां। सौहार्द्यमुन्मीलयात् ऐश्वर्योन्मुखमेधतां जगदिदां शान्तिस्वरं भावयात्, शान्तिस्वरं भावयात्, शान्तिस्वरं भावयात्। एतावत्पर्यन्तं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरेण अभिनीतं रूपकम् अशोकविजयं। तत्र पात्रपरिचयः एवमस्ति। सूत्रधारः सुधर्मा, एंटिगोनस् राजेश नंद अग्रे आगच्छतु। पारिपार्श्वकः शिवः दिव्यज्योतिपण्डा, सेनाध्यक्षः विष्णुः, पौरप्रमुखः आशीष पंडा, राजदूतः शंकरप्रसाद शतपथी, राजदूतः सामन्तरायः सौम्यरंजन पंडा, कुलगुरुः सर्वज्ञः ब्रह्म अभिजित दास, ऋषिकुमारः देवगण शक्तिप्रसाद रथ,
ऋषिकुमार देवगण राधानाथ मिश्र, घातक देवगण भव्यकेतन महापात्र, अंगरक्षक वेदप्रकाश महापात्र, अंगरक्षक अजश्च समीप बाबू, द्वारपाल सिद्धेश्वर पाढ़ी, राजा अशोक सिद्धार्थ शंकर स्वाई, सेनापते माता सखी च एएस सायंका शर्मा, वनश्री स्वर्णलिपि आचार्य, वनमाला रश्मिता पात्र, राजसेविका देवी मनीषा साहू, राजसेविका देवी लक्ष्मीप्रिया शरण, नेपथ्ये संगीतम ए मणियाव राव, संगीत निर्देशनम विनायक मिश्रा, आहार्यम नृत्यम सुरजित महापात्र, रूपसज्जा रमेश महांती, मंचसज्जा सिद्धार्थ समीप बाबू शंकर आशीष प्रकाश नीरज खेमरिया, प्रबंधनम डॉक्टर नवीन कुमार प्रधान, मार्गदर्शनम सूर्यमणि रथे एवं प्रोफेसर शंभुनाथ मालिक, परिकल्पना नाट्य निर्देशम धर्मेंद्र कुमार सिंहदेव, प्रस्तुति श्री सदाशिव परिसर पुरी। अहम आचार्यान आजाद मिश्र महाभागान एवमेव भोपाल परिसरस्य निदेशकान् एवमेव अस्य नाट्यमहोत्सवस्य संयोजकान् च सम्प्रार्थये कृपया मञ्चमागत्य छात्राणां संवर्धनं कुर्वन्तु। वयमपि करतलध्वनिना एतेषां संवर्धनं करिष्यामः। समेषामपि धन्यवादं वयं प्रकटयामः। इतः परं 15 निमेषेभ्यः परम् एकलव्य परिसरछात्रैः अभिनीयते अमरमङ्गलम्। अमरमङ्गलं नाम रूपकम् आदितः चतुर्थाङ्कं यावत् अमरमङ्गलं रूपकम् अभिनीयते छात्रैः। अतः तस्य परिसरस्य ये निर्देशकाः कृपया मंचसज्जाम् एवमेव छात्राश्च निवेद्यन्ते।